शरण्याम् अनन्यशरणः शरणमहं प्रपद्ये। ॐ देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्लोकमिच्छामि तत्त्वतः। ईश्वरोवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यात् गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं तस्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्य महिमाद्यष्टसिद्धिदं किमत्र बहुमोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमना शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिर्मितयुक्तां सदा शक्तिवेदीं सरसिजनयने सरोजहस्ते धवलकरां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमभ्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं हरितिं सतितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवां अनुग्रहपदां बुद्धिमनकां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियं भास्करीं बिल्वनिलयां परारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं सदा सौम्यां शुभप्रदां नृपवेश्वरानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रवहारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं राशीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलहरिवरब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुभक्तमलवासिनी विश्वमाता श्रीरोदते कमलकोमलकर्कगौरी लक्ष्मी प्रसीद सततं ममतां शरण्ये। त्रिकालं योचते विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदैस्ततः।
भृगुवारे सदन्धीमान् पठेद्वत्सरमातरम् अष्टैश्वर्यमवाप्नोति कुबेरैव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापनं शतम् श्रियमवाप्नोति कोटिजन्मदरिद्रतः भक्त्यान् भोगान् अस्यास्तायुज्यमाप्नुयात् प्रातःकाले पठेत् नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम् हरिः ॐ शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य कुलवक्त्राद्यात् कार्यवृत्त्यापरशतं विघ्नं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मकं वन्दे सुखदारं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैष्णवाय उवाच श्रुत्वा धर्मान् शेषेण भावनानि च सर्वशः युधिष्ठिरशान्तनं परमेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा केकं परायणं सुमन्तः कं तमर्चन्तः प्राप्नुयुर्मां वा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं च परमुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीकृष्ण उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवन्नामसहस्रेण पुरुषः सर्वोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवन्नमस्यं च यजमानस्तदेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाद्रशं सुवन्नित्यं सर्वदुःखादियो भवेत् ब्रह्मण्यं सर्वकर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यत्हत्या पुण्डरीकाक्षं स्मरेरच्चेन्नः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगत्रये तस्य लोकप्रधानस्य जगन्नाथस्य भूतले विष्णोर्नामसहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिर्गीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो निःसृतः देवो भगवान् देवकीसुतः अमृतां शुभवो बीजं शक्तिर्देवकीनन्दनः कृसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धो मानवजीवीजं देवकीनन्दनः सृष्टेति शक्तिः उद्धवः शोभनो देवैः परमो मन्त्रः शङ्करनन्दकी चक्रीतिकीलकम् शारङ्गसंवादकालैत्यस्त्रम् तथाङ्गपाणिरक्षोभेति नेत्रम् विशामासामदस्नामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुस्सुदर्शनकालैति दिग्बन्धः श्रीविश्वरूपैर्ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनामजपे विनियोगः ध्यानम्
स्फटिकमणिनिभय मौक्तिकैर्मण्डिताभ्याम् शुभ्रैरभ्रैरपत्रैर्वैरचिलैर्मुक्तैर्वस्त्रैः आनन्देन पुनीयादरिनलिनकदा शङ्खमा